ओम श्री पंचायुध स्तोत्रम् सशक्रशंकर सगदापि शार्कं पीतांबरं कौस्तुभवत्सचिह्नं श्रिया समेतोज्ज्वल शोभितांगं विष्णुं सदाहं शरणं प्रपद्ये स्फुरत्सहस्रारशिखादितीव्रं सुदर्शनं भास्करकोटितुल्यम् सुरद्विषां प्राणविनाशि विष्णो चक्रं सदाहं शरणं प्रपद्ये विष्णोर्मुखोद्धानिलपूरितस्य यस्य ध्वनि दानवदर्पहन्तान्तं पाञ्चजन्यं शतकोटिशुभ्रं शङ्खसदाहं शरणं प्रपद्ये यज्ञानिनावश्रवणात् पुराणां वेदांशु निर्मुक्तभयानि सन्ध्यः पतन्ति दैत्याशनिभानवर्षि शार्कं सदाहं शरणं प्रपद्ये हिर्मयी मेरुसमानपार्श्वपाटां कौमोदकीं दैत्यकुलैकहन्त्रीं वैकुण्ठवामाग्रकराभीष्टां गदां सदाहं करणं प्रपद्ये रक्षोऽसुराणां करिणोग्रकण्ठच्छेदशिरशोधिनदिग्वदारां तं नन्दकं नाम हरेः प्रदीप्तं खड्गं सदाहं शरणं प्रपद्ये इदं हरेः पञ्चमहायुधानां स्तवं पठेद्योत्समदिनं प्रभाते समस्तदुःखानि भयानि सद्यः पापानि पश्यन्ति सुखा विशन्ति। इति श्री पंचायुध स्तोत्रं संपूर्णम्।